रविवारी म्हणावयाचे नवग्रह स्तोत्र. जपाकुसुम संकांशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं. दधि शङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्. धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्. प्रियङ्गुकलिकाश्यामं रूपेणाप्रतिमं बुधम् सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम्. देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम्. हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्. नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्. अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनम् सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्. पलाशपुष्पसङ्कांशं तारकाग्रहमस्तकम् रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्. इति व्यासमुखोद्गीतं यः पठेत् सुसमाहिताः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यते. नरनारी नृपाणां च भवेद्दुःस्वप्ननाशनम्. ऐश्वर्यम् अतुलं तेषाम् आरोग्यं पुष्टिवर्धनम्. ग्रहनक्षत्रजाः पीडास्तस्कराग्निसमुद्भवाः ताहां सर्वां प्रशमं यान्ति व्यासो ब्रूतेन संशयाः. इति व्यासविरचितं नवग्रहस्तोत्रं सम्पूर्णम्.